ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठे तावत् वयं बहुव्रीहि समासे भवामः। त्रयस्त्रिंशः पाठः प्रवृत्तः गतपाठः। तत्र कुम्भपदीषु च इति सूत्रं पठितं। कुम्भपद्यादिगणः कश्चन वर्तते। तस्मिन् गणे पादस्य लोपः ङी प्रत्ययः च निपातितः। कुम्भपदी इत्यादयः प्रयोगाः दृष्टाः। ततः संख्यासु पूर्वस्य इति सूत्रं पठितम्। संख्यासुपूर्वस्य पादशब्दस्य लोपः भवति। अतः संख्यापूर्वकस्य द्विपात्, सुपूर्वस्य सुपात् इति उदाहरणं दृष्टम्। ततः परं वयसि दन्तस्य दतृ इति सूत्रं पठितम्। तेन किमुक्तम् इत्येतत् संख्यासुपूर्वस्य दन्तस्य दतृ इति आदेशः स्यात् इति। तत्र अस्माभिः द्विदन्, चतुर्दन्, षोडन्, सुदन्, सुदती इत्यादीनि उदाहरणानि दृष्टानि। अधुना तावत् वयम् अग्रिमं सूत्रं पठिष्यामः। अग्रिमं सूत्रं भवति एवम्: स्त्रियां संज्ञायाम् इति। स्त्रियां संज्ञायाम् इति सूत्रं तत्र साक्षात् वयसि दन्तस्य दतृ इतः परं तु नास्ति। इतः पूर्वं वयसि दन्तस्य दतृ स्त्रियां संज्ञायाम् इत्यनयोः मध्ये एकं सूत्रं वर्तते, छन्दसि च। तत्र पत्रदन्तमालभेत, उभयतत आलभते इत्यादि उदाहरणानि इत्यादीनि उदाहरणानि तत्र स्वरवैदिकप्रकरणयोः दृश्येरन् वैदिकप्रकरणे पठिष्यन्ते भवतु। ततः अग्रिमं सूत्रम् इदं भवति, स्त्रियां संज्ञायाम् इति। स्त्रियां संज्ञायाम् इति यत् सूत्रम् तत्र पदद्वयं भवति। स्त्रियाम् इति सप्तमी विभक्तेः एकवचनं भवति। संज्ञायाम् इत्यपि सप्तमी विभक्तेः एकवचनमेव भवति। दन्तस्य दतृ इति अनुवर्तते वयसि इति पदं विहाय। बहुव्रीहौ समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अनुवृत्तयश्च वर्तन्ते। ततः सूत्रार्थः क्रियते। तत्र सूत्रार्थसन्दर्भे कथयति व्याख्याता, शेषपूर्णेन सूत्रं व्याचष्टे इति। नाम शेषसूत्रे अवशिष्टः यः भागः सूत्रार्थं कर्तुं केवलं तं योजयित्वा सूत्रं व्याख्याति इत्यर्थः। तर्हि कथं व्याख्याति तत् पश्यन्तु। दन्तस्य दतृ स्यात् समासान्तः बहुव्रीहौ इति। नाम दन्तशब्दस्य स्थाने दतृ इति आदेशः स्यात्, स च समासान्तः बहुव्रीहि समासे इति। परन्तु अपि च संज्ञायां गम्यमानायाम् इति विषयद्वयम् अत्र उक्तं वर्तते। कथयति अग्रे व्याख्याता,
वयो विशेषानवगमेऽपि वयो विशेषस्य अनवगमेऽपि अवगमनं यदा न भवति अथवा अनवगमन प्रसंगे अपि प्राप्त्यर्थम् इदम्। अतः अत्र इदानीं वयसि इति पदस्य अथवा वयसः निर्बन्धः नास्ति। तत्र वयसः भिन्ने प्रसंगे अपि इदं भवति इति अर्थः। अस्तु, उदाहरणे प्रविशामः। उदाहरणं किं तत्र उक्तम् इति चेत् अयोदति, फालदति इति। तत्र अयोदति इत्यस्य कथं विग्रहः कर्तव्यः इति चेत् अयः ज्ञायते। अयः नाम लौहः, अतीव कठोरः पदार्थः भवति, धातुविशेषः भवति लौहः इति। तर्हि अस्य विग्रहः कर्तव्यः। अयः इव दन्ताः यस्याः सा अयोदति इति। तत्र अयस् सु दन्तजस् इति अलौकिक विग्रहः भवति। समासः अनेकमन्य पदार्थे प्रातिपदिक संज्ञा सुबुलुक अयस् दन्त इति अवशिष्यते। तत्र अयस् इति सकारस्य रुत्वं, ततः हसि च इत्यनेन उत्वं गुणः अयो दन्त इति लभ्यते। तत्र स्त्रियां संज्ञायाम् इत्यनेन सूत्रेण दन्त इति शब्दस्य स्थाने दतृ इति आदेशः क्रियते। दतृ इत्यस्य दत् इति अवशिष्यते। अयमादेशः ऋत् ऋ वर्णश्च उकि अन्तर्भवति इति कृत्वा उगितश्च इत्यनेन सूत्रेण ङीप् अयोदत् ई अयोदति सु सस्य सु हलङ्ग्यादेन सोर्लोपः अयोदति इति प्रयोगः सिद्धः भवति। प्रकृते पुंलिङ्गवत् नुम् तु न भवति। यथा द्विदन् चतुर्दन् इत्यादिषु यथा नुम् श्रुतः तद्वत् अत्र नुम् तु न भवति। कुतः? सर्वनामस्थानसंज्ञकस्य प्रत्ययस्य परतः अभावात्। अत्र तु ङीप् अस्ति, सर्वनामस्थानसंज्ञकः प्रत्ययः नास्ति। न च शप्शनोर्नित्यम् इत्यनेन अत्र नुम् शङ्क्यः, शपः शनः च अप्रसङ्गात्। अतः नुमः अभावः एव अत्र भवति। अयं च विषयः अस्माभिः गतपाठे विस्तरेण चर्चितः। एवमेव फालदति इत्यपि भवति। तत्र अपि विग्रहः एवमेव। फालः इव दन्ताः यस्याः सा। अन्या सर्वापि प्रक्रिया पूर्ववदेव। फालसु दन्तजस् अन्यत् सर्वमपि कार्यम् अयोदति इति वदेव। फालः नाम तत्र हलस्य अग्रभागविशेषः यः भूमौ प्रविशति, तीक्ष्णः भवति, त्रिकोणाकारः भवति। भूमौ प्रविश्य यदा वृषभौ हलं कर्षयतः तदा भूमौ प्रविश्य भूमेः कर्षणाय, भूभागस्य विदारणाय, मृदः विदारणाय कर्षणाय वा तस्य तत्र प्राधान्येन प्रयोजनं भवति। तद्विना हलः हलत्वं न प्राप्नोति। तत्र भाषादिषु फाला फाली इत्यादि व्यवहारः अथवा फाळा फाळी इत्यादि व्यवहारः श्रूयते, नाम संस्कृतेतर भाषासु अपि भवतु।
एवं तर्हि उदाहरणद्वयम् इदं भवति। कथयति व्याख्याता संज्ञाविशेषौ इमौ, नाम एतौ शब्दौ संज्ञाविशेषौ स्तः इत्यर्थः। नाम अयोदति कस्याश्चिन् नाम, फालदति इत्यपि कस्याश्चिन् नाम इत्यर्थः। कथयति संज्ञायां किं नाम संज्ञायां गम्यमानायामेव अयं विषयः, यत्र संज्ञा न गम्यते तत्र नायं विषयः इति। समदन्ति इत्यत्र संज्ञा न गम्यते, तत्र कथं विग्रहं प्रदर्शयति। समाः दन्ताः यस्याः इति विग्रहः भवति इति। समाः नाम तुल्याः, समानाः इति। अत्र समदन्त नाम एषा कस्यचित् संज्ञा नास्ति, अत्र संज्ञायाः आख्या नास्ति, परन्तु काचित् स्त्री वर्तते, तस्याः दन्ताः समाः सन्ति इति कृत्वा तस्याः नाम नास्ति समदति अथवा समदन्ता इति। अतः तस्याः नाम्नः अभावात् नाम संज्ञायाः अभावात् अत्र दत्रादेशोऽपि न भवति दन्तशब्दस्य स्थाने, अतः समदन्तः इत्येव तत्र व्यवह्रियते। समदन्ती इत्येव तत्र व्यवह्रियते। तत्र कथयति नासिकोदरौष्ठजङ्घः दन्तकर्णशृङ्गाच्च इति स्त्रीप्रत्ययप्रकरणे अस्माभिः तत्र दन्तोत्तरपदात् स्त्रियां ङीष् प्रत्ययः पठितः, तेन प्रकृते ङीष् प्रत्ययः भवति। कस्मात् समदन्त इति शब्दात्, समदन्त इति बहुव्रीहिस्थात् शब्दात्। तर्हि समदन्त इ भत्वा तकारोत्तरवर्ती अकारलोपः, समदन्तु इ समदन्ती, सु हल्ङ्यादिना तस्य लोपः, समदन्ती इति रूपस्य सिद्धिर्भवति इत्यर्थः। एवं किल। एवं तर्हि एतावान् विशेषः स्त्रियां संज्ञायाम् इति सूत्रगतः भवतु। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते विभाषास्यावारोकाभ्याम् इति। अष्टाध्याय्यामपि साक्षात् अग्रिमम् एव इदं सूत्रं वर्तते, अतः तमेव क्रमम् अनुसृत्य व्याख्यात्रा अत्रापि तल्लिखितम्। विभाषा इति प्रथमा विभक्तेः एकवचनम् अस्ति। स्यावारोकाभ्याम् इति पंचमी विभक्तेः द्विवचनं वर्तते। तत्र श्यावारोकाभ्याम् इत्यत्र अस्ति इतरेतरयोगद्वन्द्वः। कथं श्यावश्च आरोकश्च, श्यावारोकौ ताभ्याम् श्यावारोकाभ्याम् इति। एवं खलु। शेषपूर्णेन सूत्रं व्याचष्टे इति कथयति व्याख्याता। तन्तस्येति अत्रापि यावद् वाक्यं सूत्रस्य अवगमनाय अपेक्षितं तावत् वाक्यं सूत्रेण सह योजयित्वा पठित्वा सूत्रार्थं कुर्वन्नस्ति। किमुक्तवान् पश्यन्तु। दन्तस्य दत्र स्यात् बहुव्रीहौ अर्थात् विभाषा अर्थात् विकल्पेन। श्यावारोकाभ्याम् नाम श्यावशब्दात् परः यदा दन्तशब्दः भवति बहुव्रीहौ तदा, अपि च अरोक इति शब्दात् परः दन्तशब्दः भवति बहुव्रीहौ यदा तदा तत्र तादृश श्यावपूर्वपदस्य दन्तशब्दस्य अथवा अरोकपूर्वपदस्य दन्तशब्दस्य स्थाने दत्रादेशः भवति। दन्त इति शब्दः दत्रादेशं लभते इत्यर्थः इति सूत्रार्थः। समीचीनम्। इदानीं तत्र उदाहरणं पश्यामः। एकम् उदाहरणं वर्तते। श्यावदन् विकल्पेन अयं दत्रादेशः भवति, अतः उदाहरणद्वयं भविष्यति। श्यावदन् श्यावदन्तः, अरोकदन् अरोकदन्तः इत्येवं रीत्या। श्यावदन् इति साधयामः आदौ। कथं विग्रहः
चेत् व्याख्यात्र विग्रहः दर्शितः। श्यावाः नाम धूम्राः दन्ताः यस्य इति विग्रहः इति एवं खलु। नाम धूम्रवर्णाः सन्ति यस्य दन्ताः। कस्य भवितुमर्हन्ति? यः प्रतिदिनं दन्तधावनं न करोति। धूम्रे च यथा वर्णः भवति तथा तस्य वर्णः जातः वर्तन्ते। प्रकारान्तरेण दुष्टपदार्थसेवनेन अपि भवितुमर्हन्ति। केचन मादकपदार्थम् अपि खादन्ति। तमालपदार्थं तम्बाकु इत्युच्यते खलु, तद् अधिकसेवनेन अपि दन्तानां तथा वर्णः जायते। अथवा दन्तानां सम्यक्तया तत्र रक्षणं न क्रियते, धावनं न क्रियते यदि, तदापि एतादृशः वर्णः भवितुम् अर्हति। भवतु प्रकारान्तरेण अपि भवितुमर्हन्ति। इमानि एव कारणानि इति न, अस्माभिः उदाहरणं साध्यमानं वर्तते। श्यावाः नाम धूम्राः दन्ताः यस्य कथयति। नाम धूम्राः इति अर्थः कुतः स्वीकृतः श्यावशब्दस्य तद् कथयति। किं कथयति? श्यावः स्यात् कपिशो धूम्रः इत्यमरः। कपिशः इत्यपि अर्थः वर्तते, धूम्रः इत्यपि अर्थः वर्तते। कस्य? श्याव इत्यस्य शब्दस्य इति। कपिशः नाम ईषत् पीतवर्णत्वमपि भवति इति। तर्हि प्रकृते समासः प्रातिपदिकसंज्ञा सुब्लुक् किम् अवशिष्य समासः केन? अनेकमन्यपदार्थे इत्यनेन। का स्थितिः लब्धा? श्यावदन्त इत्यवस्थायां विभाषा श्यावारोकाभ्याम् इत्यनेन दन्तशब्दस्य स्थाने दतृ आदेशः दत् इति अवशिष्यते। श्यावदत् सुप्रत्ययः उदिजां सर्वनामस्थाने इत्यादिना सूत्रेण नुमागमः। श्यावदनत सु संयोगान्तलोपः, तकारस्य लोपः भवति, संयोगान्तस्य लोपः इत्यनेन श्यावदन्सु। अत्र संयोगान्तलोपस्य असिद्धत्वात् सर्वनामस्थाने च सम्बुद्धौ इत्यनेन उपधः दीर्घः न भवति इत्येकः विषयः। किञ्च न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारलोपः अपि न भवति इति अपरः विषयः। अतः असिद्धत्वात् तत्। अतः श्यावदन् इत्येव प्रयोगः भवति दत्रादेशपक्षे। अयं च असिद्धत्वविचारः अस्माभिः गतपाठे विस्तरेण विचारितः। भवतु पक्षे तु दत्रादेशः न भवति इति कृत्वा श्यावदन्तः इत्यपि प्रयोगो भवति इत्यर्थः। अग्रिमम् उदाहरणं पश्यामः। अरोकाः कः अर्थः कृतः? अर्थात् अदीप्ताः अथवा अछिद्राः वा दन्ताः यस्य सः कः भवति? अरोकदन्तः भवति इति। अदीप्ताः नाम न दीप्यन्ते यस्य दन्ताः। तत्रापि कारणानि विविधानि भवितुम् अर्हन्ति। दन्तानाम् अस्वच्छता अथवा यत्किमपि। अत्रापि समानरूपेणैव रूपसिद्धिः। पूर्वपदम् अरोक इति भवति तावदेव। अन्या रूपसिद्धिः यथा अस्माभिः श्यावदन् श्यावदन्तः इत्यत्र साधिता तद्वदेव प्रकृते अपि अरोकदन् अरोकदन्तः इत्यपि सिद्ध्यति इत्यर्थः। इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। समीचीनं भवतु। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रम् एवं भवति। किम्? अग्रान्तशुद्धशुभ्रवृषवराहेभ्यश्च इति। साक्षात् अग्रिममेव सूत्रं भवति अष्टाध्याय्याम् अपि। अष्टाध्यायिवत् अत्रापि अपिकारः कौमुद्यै योजनीयः, न तु अष्टाध्याय्यै। अष्टाध्याय्यै कुतः? मूलं तु अष्टाध्यायी खलु, ऋषिवचनं तु अष्टाध्यायी। अस्तु।
अग्रांत शुभ्र कथं पदच्छेदः इति चेत् प्रथमं पदं भवति अग्रांत शुद्ध शुभ्र वृषवराहेभ्यः इति अस्ति प्रथमं पदम्। द्वितीयं पदं भवति च गतसूत्रात् विभाषा इत्यनुवर्तते। ततः अपि गतसूत्रात् दन्तस्य दतृ इत्यनुवर्तते। बहुव्रीहौ समासाः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अनुवृत्तयः च आयान्ति। सूत्रार्थः क्रियते एभ्यः एभ्यः नाम अग्रांत शुद्ध शुभ्र वृषवराहेभ्यः दन्तस्य दतृ आदेशः वा स्यात् विकल्पेन भवति इत्यर्थः। समीचीनम्। अस्तु, तत्र अग्रांत शब्द विषये अस्ति विशेषः। विग्रह उक्तः खलु अग्रान्तश्च शुद्धश्च शुभ्रश्च वृषश्च वराहश्च अग्रांत शुद्ध शुभ्र वृषवराहाः तेभ्यः। तत्र प्रथमं पदं यद्भवति नाम समस्तपदेऽपि प्रथमं पदं यद्भवति तद्भवति अग्रांत इति। तर्हि अग्रांत शब्द विषये अस्ति विशेषः, तस्य अर्थः ज्ञातव्यः। अग्रांत इत्यस्मिन् पदे तत्र बहुव्रीहिः वर्तते। बहुव्रीहि समासद्वारा अग्रांत शब्दं विभज्य अस्माभिः तत्र अग्रांत शब्दस्य अर्थः अवगम्यते। तदर्थं व्याख्याता कथयति। किं कथयति पश्यन्तु। अग्रः अर्थात् अग्रशब्दः अन्ते अवसाने यस्य सः अग्रान्तः एवं किल इति अभिप्रेत्य उदाहरति। नाम अग्रांतादयः सूत्रे ये परिगणिताः ते यदा दन्तशब्दात् पूर्वं भवन्ति तदा दन्तशब्दात् अपि च बहुव्रीहौ अयं प्रसङ्गः तदा दन्तशब्दस्य दत्रीति आदेशः अस्तु। परन्तु तत्र अग्रांत इत्यनेन कः अर्थः अवगन्तव्यः इति चेत् दन्तशब्दात् पूर्वं तादृशः शब्दः भवेत् यः शब्दः अग्रान्तः भवति। एवं खलु। उदाहरणे तत् स्पष्टी भविष्यति। किमुदाहरणं? कुड्मलाग्रदन् अथवा कुड्मलाग्रदन्तः इति उदाहरणद्वयं भविष्यति। कथं विग्रहः पश्यन्तु। कुड्मलानाम् अर्थात् मुकुलानाम् अग्राणि तानि इव दन्ताः यस्य इति विग्रहः। कस्य? कुड्मलाग्र इत्यस्य। कुड्मलाग्राणि इत्यस्य। कुड्मलाग्राणि इव दन्ताः यस्य स कुड्मलाग्रदन् अग्रान कुड्मलाग्रदन् इति उदाहरणं साधनीयं वर्तते खलु। तर्हि कुड्मलानां मुकुलानाम् अग्राणि भवन्ति कुड्मलाग्राणि इति। तर्हि पश्यन्तु, कुड्मलाग्राणि इति पदम् अग्रान्तं वर्तते। अत्र मूलशब्दः कः? कुड्मलाग्र इति। कुड्मलाग्र इति शब्दः अग्रान्तशब्दः वर्तते। अतः एतादृशम् अग्रान्तपदं यदा पूर्वपदं भवति बहुव्रीहौ उत्तरपदं च भवति दन्त इति पदम्, तदा तत्र दतादेशः अथवा दत्रादेशः विकल्पेन भवति इति। कुड्मलं ज्ञायते किल। नाम तदेव पुष्पाणि यानि भवन्ति तेषां पुष्पाणां पूर्णविकासात् प्राक्तनस्थितिः भवति। यथा कोमलः सुकोमलः किसलयः भवति तद्वत्। भाषान्तरे हिन्द्यां कली इति व्यवहारः भवति। अपरं नाम तस्य मुकुलः
मुकुलम् इत्यपि व्यवहारः अस्ति। अतः एव व्याख्यात्रा उक्तं किम् कुड्मलानां मुकुलानाम् इत्युक्तम्। एवं खलु। अतः आदौ अत्र कुड्मलाग्रशब्दस्य एव अस्माभिः रूपसिद्धिः साधनीया। कुतः कुड्मलाग्रात् कुतः अग्रान्तात् यदा दन्तशब्दः परे भवति तदैव तदा तस्य दत्रादेशः विकल्पेन भवति। अतः अग्रान्तशब्दः प्रकृते सम्पादनीयः आदौ कुड्मलाग्र इति। अतः कुड्मलाग्र इति अग्रान्तशब्दः लभ्यते। तदा च विग्रहः क्रियते। नाम तद् कुड्मलानां मुकुलानाम् अग्राणि तानि इव नाम कुड्मलाग्राणि इव दन्ताः यस्य इति विग्रहः भवति। अत्र कथं विग्रहः कुड्मलाग्राणि इव दन्ताः यस्य नाम अस्य दन्ताः तथा सुकोमलाः वर्तन्ते अथवा तथा दृश्यमानाः वर्तन्ते यथा कुड्मलाग्राणि भवन्ति इत्यर्थः। अतः प्रकृते अलौकिक विग्रह भवति कुड्मलाग्र जस् दन्त जस् इति। अनेकमन्य पदार्थे इति समासः प्रातिपदिक संज्ञा सुबुलुक कुड्मलाग्र दन्त इति लभ्यते। अत्र पश्यन्तु तर्हि दन्तशब्दात् पूर्वम् अग्रान्तशब्दः वर्तते अथवा दन्तपदात् पूर्वम् अग्रान्तपदं वर्तते। तच्च अग्रान्तपदं वर्तते कुड्मलाग्र इति। एवं खलु। ततः प्रकृते दन्त शब्दस्य दत् इति आदेशः विकल्पेन सुप्रत्यये सति नुमि सति संयोगान्तलोपे सति कुड्मलाग्रदन् इति प्रयोगः सिद्धः भवति। यत्र तु दत्रादेशः न भवति तत्र कुड्मलाग्रदन्तः इत्येव प्रयोगः भवति। दन्तशब्दः यथावत् श्रूयते इत्यर्थः। अन्यानि उदाहरणानि अविशेषेण अविशेषत्वान्नोक्तानि मूले ग्रन्थकारेण तानि व्याख्याता कथयन् वर्तते। अग्रिमः शब्दः वर्तते शुद्धशब्दः क्व सूत्रे। अतः उदाहरणद्वयं शुद्धदन्तः इति सिद्ध्यति। कथं विग्रहः शुद्धाः दन्ताः यस्य। अग्रे शुभ्रशब्दः वर्तते अतः विग्रहः शुभ्राः दन्ताः यस्य शुभ्रदन्तः रूपद्वयम् इदं लभ्यते। ततः अग्रे वृष इति शब्दः वर्तते। शुद्ध इत्यस्य तु अर्थं भवन्तः जानीयुः। शुभ्र इत्यस्यापि अर्थः स्पष्टः स्यादेव इति अहं भावयामि। शुभ्रः नाम श्वेतः। अग्रे वृषदन्ता इव दन्ताः यस्य सः वृषदन् अथवा वृषदन्तः। वृषः नाम वृषभः। तस्य यथा दन्ताः भवन्ति तद्वत् दन्ताः यस्य सः वृषदन् अथवा वृषदन्तः। अत्र सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इत्यनेन समासः वक्तव्यः। यतः वृषदन्ताः इव दन्ताः इति विग्रहे सति वृषदन्त जस दन्त जस इति अलौकिक विग्रहः लभ्यते। तर्हि तत्र उपमानवाचक शब्दात् परः यः दन्तशब्दः तस्य लोपः भवति। ततः परं वृषदन्त इति अवशिष्यते उष्ट्रमुख इत्यादिवत्। अस्तु। अग्रिमः शब्दः वर्तते वराह शब्दः सूत्रे। अतः तस्यापि विग्रहः कथं वराहदन्ताः इव दन्ताः यस्य सः वराहदन्तः। सः कश्चन पुरुषोऽपि भवितुम् अर्हति अथवा अन्योऽपि कश्चन भवितुम् अर्हति। अपि च स्त्रीलिङ्गे अपि रूपाणि अत्र अवगन्तव्यानि। स्त्रीलिङ्गे कथं भविष्यन्ति श्यावदती श्यावदन्ती अरोकदती अरोकदन्ती न क्षन्तव्यः। वयम् अग्रान्त इति सूत्रविषये पठन्तः स्मः। कुड्मलाग्रदती कुड्मलाग्रदन्ती अपि च शुद्धदती शुद्धदन्ती शुभ्रदन्ती शुभ्रदती शुभ्रदन्ती वृषदती वृषदन्ती वराहदती वराहदन्ती। स्त्रीलिङ्गे अथवा नपुंसकलिङ्गे अपि प्रयोगाः भवितुम् अर्हन्ति। एवञ्च एतावान् विशेषः
अस्मिन् सूत्रे भवन्ति अग्रान्त शुद्ध शुभ्र वृषभराहेभ्यश्च इत्यत्र। समीचीनं भवतु। अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति साक्षात् अग्रिममेव भवति अष्टाध्यायी क्रमानुसारं ककुदस्यावस्थायां लोपः इति। ककुदस्य षष्ठी विभक्तेः एकवचनम्, अवस्थायाम् इति सप्तम्यन्तम्, लोपः इति विधीयमानं प्रथमान्तम्। समीचीनम्। सूत्रार्थानोक्तः अस्माभिः सः अवगन्तव्यः, अविशेषान्नोक्तः स्यात्। व्याख्याता वदन्नस्ति, किं वदन्नस्ति पश्यन्तु। अवस्थायां गम्यमानायां ककुदस्य लोपः स्यात्, बहुव्रीहौ इत्यर्थः। समीचीनम्। तत्र ककुदशब्दस्य अर्थः भवद्भिः ज्ञायेत इति अहं चिन्तयामि। तत्र वृषभः स्मर्तव्यः, तस्य वृषभस्य पृष्ठदेशे उपरि, बाह्वोः उपरि कश्चन आकृतिविशेषः इव दृश्यते। सः ककुदः भवति, तत् ककुदं भवति नपुंसकलिङ्गे। व्याख्यात्रापि तत्र कथयिष्यते, तस्य अर्थः कोशप्रामाण्यपूर्वकं कथयिष्यते। वयं तमपि अर्थं पठिष्यामः। अस्तु, तर्हि अवस्थायां गम्यमानायाम् एव तत्र ककुदस्य लोपः भवति इति कथयति। आहारकालादिकृतः अवयवानाम् उपचयापचयश्च अवस्था इत्युच्यते। उपचयोपचयश्च अवस्था इत्युच्यते। यद्यपि अवस्था विषये अस्माभिः तत्र वयसि प्रथमे इत्यत्र विचारितं, यथा बाल्यावस्था, कौमारावस्था, यौवनावस्था, वृद्धावस्था इत्यादयः। इदमपि एकं लक्षणं वर्तते अवस्थायाः। किं कथयति? आहारकालादिकृतः, आहारद्वारा अपि च कालद्वारा कृतः। कः कृतः? अवयवानाम् उपचयः। उपचयो नाम वृद्धिः, अपचयः नाम क्षयः। अवस्था इत्युच्यते, एवं खलु? अतः अयम् उपचयः, अयं च अपचयः, नाम एषा वृद्धिः अथवा अयं क्षयः आहारादिकालकृतः भवति। सम्यक्तया भुज्यते तर्हि शरीरस्य अवस्था भिन्ना एव प्राप्ता भवति। सम्यक् आहारः स्वीक्रियते, न्यूनं भुज्यते, सम्यक् न भुज्यते तर्हि पुष्टम् अपि शरीरं कृशं भवति अथवा रोगयुक्तम् अपि जायते। एवं कालवशात् अद्य कालः अस्ति, 15 वर्षाणि अतीतानि, अतः किशोरावस्थायाम् अस्मि, ततः यौवनावस्थां प्रति प्राप्नुवन् अस्मि। 70 वर्षाणि अतीतानि, ततः कालः अतीतः, अतः इदानीं वृद्धावस्था आगता। अवयवानां नाम अङ्गानां, शरीरस्य अङ्गानाम् उपचयः अपचयश्च अवस्था इत्युच्यते। अस्तु, अग्रे कथयति, व्यवस्थां परिचाय्य अग्रे कथयति। किं कथयति? बलिवर्ददोर्मूलगतः बाल्ये उद्भूतः अवयवः ककुदम् इति। बलिवर्दः भवति, बलिवर्दः नाम वृषभः, तस्य दोर्मूलगतः, तस्य दोर्मूलगतः, दोः नाम
दोः नाम बाहुः। अस्मिन् विषये अस्माभिः पद्दन्नो मासृन्निषसन् यूषन् दोषन्, तत्र दोषन् इति शब्द पठनसमये पठितम् आसीत् विस्तरेण। दोः नाम बाहुः। अतः बाहुमूलगतः नाम तस्य बाहुः भवतः खलु कस्य, बलिवर्दस्य, वृषभस्य। मानववत बाहुः तु न भवति, परन्तु पुरतः विद्यमानौ पादौ ततः उपरि किञ्चित् भागं यदा पश्यामः सः बाहु नाम तस्य पुरतः विद्यमानयोः पादयोः जानुनोः उपरि तनं भागं यदि पश्यामः सः बाहुवत् दृश्यते। तस्य बाहुः इति व्यवहारः, दोः इति व्यवहारः। तन्मूलगतः, तस्य मूले नाम तस्य मूलं कुतः आरभ्यते नाम उपृष्टात् ग्राह्यं नाम मूलगतः नाम तस्य मूलभागः यः वर्तते ततः गतः नाम उद्भूतः कः, बाल्ये गतः, बाल्ये उद्भूतः, बाल्ये उत्पन्नः अवयवः ककुदं भवति। क्वचित् भाषासु अहं मम मातृभाषां कथयामि चेत् तत्र चूड इत्युच्यते। अपि च अस्माकं भारतीयाः गावः ये भवन्ति तेषाम् इदं ककुदम् अवश्यं भवति। गवाम् अपि भवति, गवाम् अपि भवति, अर्थात् गवाम् नाम स्त्रीलिङ्गे, अपरः गवाम् शब्दः इति पुल्लिङ्गे अवगच्छन्तु। वृषभाणामपि भवति, गवामपि भवति। अद्यत्वे तु न भवति, अद्यत्वे जर्सी गावः ये दृश्यन्ते तेषां तु न भवति। अतः ते अपभ्रंशगावः दुष्टेन मानवेन एव अपभ्रंशता तेषु उत्पादिता वर्तते। अस्तु, दुष्टेन कुतः इति किमर्थं कथयामि इति चेत् प्रकृत्या सह अव्यवहारः एषः। शूकरस्य अथवा वराहस्य शुक्रम् आदाय बलिवर्दस्य शुक्रम् आदाय ततः गर्भाधानं कृत्वा अन्यदेव निष्ठम् उत्पादयन्ति। तत्तु प्रकृतेः नाशाय एव। तदेव च जायमानमस्ति अद्यत्वे, किमन्यत् भवतु। अतः तत् ककुदं भवति। इदानीं ककुद शब्दस्य अर्थः बोधितः, अवस्था का भवति इति बोधितं, सूत्रस्य अर्थोऽपि बोधितः, एवं खलु। उदाहरणे प्रविशामः। उदाहरणं किम्? अजातककुत् इति उदाहरणं साधनीयं वर्तते, एवं खलु। अजातं ककुदम् अस्य, प्रकृते तत्र नाम विकल्पेन अयं विधिः नास्ति, लोपः भवत्येव। तर्हि अजातं ककुदं अस्य अथवा यस्य, कस्य, बलिवर्दस्य अथवा वृषभस्य, बालवृषभस्य इत्यर्थः, एवं खलु। अतः तत्र अजातसु ककुदसु इति अलौकिकविग्रहः समासः अनेकमन्यपदार्थे इति प्रातिपदिकसंज्ञा सुब्लुक्। का स्थितिः लब्धा? अजात ककुद इत्यवस्थायां, ककुदस्यावस्थायां लोपः इत्यनेन ककुदशब्दस्य लोपः समासान्तः भवति। स च दकारोत्तरवर्ती अकारः यः वर्तते तस्य भवति। समासान्तत्वात् अथवा अलोन्त्यस्य परिभाषायाः प्रवृत्तेः किमवशिष्यते? अजात ककुद इति अवशिष्यते। सुप्रत्ययः हल्ज्ञानलोपः तत्र वावसाने इत्यनेन विकल्पचर्तद्वारा अजातककुत् अजातककुद इति रूपद्वयं लभ्यते, खलु। एषः अवस्थाविशेषः। अत्र अवस्था गम्यमानः वर्तते, नाम सः बलिवर्दः अथवा सः वृषभः अथवा बालवृषभः अधुना बाल्यावस्थायाम् अस्ति। मातुः गर्भात् उत्पन्नस्य अस्य मासः गतः, मासं गतः। अतः एषः
कनिष्ठतां भजते, नाम अस्य अवस्था तादृशी वर्तते। अधुना अस्य पूर्णतया ककुदं विकासं न प्राप्तवद् वर्तते। यथा यथा मातुः स्तन्यं पीत्वा आहारादिकं भुक्त्वा कालः च किञ्चित् गतः भविष्यति, ततः परम् अस्य पृष्ठदेशे अपि ककुदम् उद्धृतं भविष्यति, ककुदम् उपरि आगतं भविष्यति, यदा एषः किशोरावस्थातः यौवनावस्थां प्रविशन् भविष्यति। अतः अवस्था प्रकृते गम्यमाना वर्तते, अतः ककुदशब्दस्य लोपः भवति इत्यर्थः। अग्रिमम् उदाहरणं पूर्णककुत्। पूर्णककुत् तु नन्दी एव जातः वर्तते, यः युवा अस्ति सः। तत्र कथं विग्रहः? पूर्णं ककुदम् अस्य इति विग्रहः। कथयति अग्रे? युवा इत्यर्थः। पूर्वं किं? पूर्वं कः अर्थः उक्तः? बालः इत्यर्थः। एवञ्च अवस्थायां गम्यमानायामेव एषा व्यवस्था इत्यर्थः। इति एतावांश्च विशेषः एतत् सूत्रगतः। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं भवति त्रिककुत्पर्वते इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। त्रिककुत् इति एकं पदं प्रथमाविभक्तेः एकवचने भवति। पर्वते इति पदान्तरं सप्तमी विभक्तेः एकवचनं भवति किल। ककुदस्य अवस्थायां लोपः इत्यस्मात् लोपः इत्यनुवर्तते। ततश्च बहुव्रीहौ समासान्ताः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। एते अधिकाराः अनुवृत्तयो वा यथावत् अत्र आयान्ति। भवतु, सूत्रार्थः ज्ञातव्यः वर्तते। सूत्रार्थः मूले तु न दत्तः, साक्षात् उदाहरणं दत्तम्। सूत्रार्थः व्याख्यात्रा क्रियमाणः वर्तते। किं कथयति पश्यन्तु। पर्वतविशेषे गम्ये इत्यर्थः अथवा गम्यमाने इत्यर्थः। त्रिककुत् इति पर्वताय उच्यमानं वर्तते। इदानीं पर्वते इति उक्तमेव खलु, सूत्रे एव उक्तं खलु पर्वते इति। किं कथयति? त्रिककुत् इति अथवा त्रिककुद् इति कृताकारलोपः, नाम ककुद शब्दस्य आकारलोपः कृतः भवति, निपात्यते पर्वतार्थे गम्यमाने इत्यर्थः। कथं विग्रहः? त्रीणि ककुदानि। प्रकृते ककुद शब्दः शृङ्गार्थे स्वीक्रियते। शृङ्गं भवति कस्य? पर्वतस्य। पर्वतस्य उपरि भागः, शिखरभागः शृङ्गम् इत्युच्यते। अतः त्रीणि ककुदानि अर्थात् शृङ्गाणि यस्य पर्वतस्य सः पर्वतः त्रिककुत् पर्वतः भवति। अतः पर्वतार्थे अयं शब्दः प्रकृते कृताकारलोपः, नाम कृतः अकारलोपः यस्य, कृताकारलोपः एव अत्र निपात्यते एतेन सूत्रेण। गतसूत्रेण प्राप्तिः नासीत् केन? ककुदस्य अवस्थायां लोपः। अतः एतेन तत्र अर्थविशेषे अत्र अकारलोपः निपातितः। अतः त्रिककुत् इति प्रयोगः भवति इत्यर्थः। एतावान् एव विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रम् एवं भवति। उद्विभ्यां काकुदस्य इति। तत्र उद्विभ्याम् इति पंचमी विभक्तेः द्विवचनं भवति। उद् च
विश्च उद्वी ताभ्याम उद्विभ्याम तत्र इतरेतर योगद्वन्द्वः काकुदस्य काकुद इति शब्दस्य तत्र षष्ठी विभक्तेः एकवचनं भवति। कथयति किं कथयति लोपस्यात् इति चेत् तदेव ककुदस्यावस्थायां लोपः इत्यस्मात् लोपः अनुवर्तते अन्ये अधिकाराः अनुवृत्तयश्च यथापूर्वम् आयान्ति। कः सूत्रार्थः इति चेत् तदेव उद्विभ्यां परस्य व्याख्याता कथयन्नस्ति उद् इत्यस्मात् परः अथवा वि इत्यस्मात् परः यः काकुद शब्दः तस्य काकुद शब्दस्य लोपः भवति तच्च अन्त्यस्य एव भवति समासान्तत्वात् बहुव्रीहौ एव च भवति न तु अन्यत्र इत्यपि अवधानं कर्तव्यम्। अतः उदाहर्यते किम् उदाहर्यते उत्काकुत् इति उत्काकुत् विकाकुत् इति उदाहर्यते। कथं विग्रहः उत्काकुत् इत्यस्य उन्नतं काकुदं यस्य इति विग्रहः क्रियते। प्रातिपदिक समासः प्रातिपदिकसंज्ञा सुबलुक् उन्नतार्थे तत्र उद् इति स्वीक्रियमाणं वर्तते अतः उद् काकुद इति आयाति। उद् काकुद इत्यवस्थायाम् उद् इत्यस्य दकारस्य चर्त्वात् खरिपरे झलाञ्चरः स्युः त तकारः लभ्यते अतः उत्काकुद इति आयाति। प्रकृतसूत्रेण काकुद शब्दस्य लोपः क्रियते। तत्र काकुद इत्यत्र विद्यमानः अन्त्यः अकारः लुप्यते उत् काकुद् इति लभ्यते। वावसाने इत्यनेन विकल्पेन चर्त्वेन उत् काकुद् इति रूपद्वयं लभ्यते। किन्नाम काकुदम् इति चेत् तत् कथयति मूलेव कथयति काकुदं तालु काकुदम् अर्थात् तालु तालु च नाम किम् इति वयं जानीमः। इचुयेषाणां तालु इत्यादि शिक्षासूत्रपठनसमये तालु शब्दः अपि अस्माभिः अवगतः तालु शब्दार्थोऽपि अस्माभिः अवगतः वर्तते। एवमेव वि शब्दात् परः काकुद शब्दः तस्यापि लोपः भवति अर्थात् तस्य अन्त्यस्य लोपः भवति। अतः तत्र उदाहरणं कथम् विगतं काकुदं यस्य इति तत्र उदाहरणम् अवगन्तव्यम्। एवं किल विगतं वा अथवा विकृतं वा इत्यपि वक्तुं शक्नुमः। विगतं तु इति न वक्तव्यं विकृतम् इत्येव वक्तव्यं वस्तुतः। नाम ये स्फुटतया उच्चारयितुं न शक्नुवन्ति खलु ते विकाकुदः भवन्ति। अस्तु एवं तर्हि प्रकृते विकाकुत् इति साक्षात् तथैव यथा उत्काकुत् इति उपसर् तद् प्रादिभेदः एव अस्ति। पूर्वम् उद् इति प्रादिः वर्तते प्रकृते वि इति प्रादिः वर्तते। एते यदा न भवति पूर्वपदत्वेन एतौ यदा न भवतः पूर्वपदत्वेन कौ उद्वी इति तदा तु लोपः न भवति इति अवगन्तव्यम्। अस्तु एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। इदानीं काकुद शब्दस्य विकल्पेन लोपव्यवस्था उच्यमाना वर्तते परन्तु तत्र निमित्तानि भिन्नानि वर्तन्ते। निमित्तं भिन्नं वर्तते। अतः सूत्रम् आदौ पठामः तदा ज्ञायते। सूत्रं वर्तते पूर्णाद् विभाषा इति। तत्र पूर्णात् इति पञ्चम्यन्तं भवति विभाषा इति प्रथमान्तं भवति। समीचीनम्। उद्विभ्यां काकुदस्य इत्यतः काकुदस्य इति आयाति। ककुदस्यावस्थायां लोपः इत्यस्मात् लोपः इति अनुवर्तते।
अतः सूत्रार्थः क्रियते। किं क्रियते, किमुच्यते चेत् सूत्रार्थः मूले तु न कृतः, अस्माभिः कर्तव्यः तावदेव। किं कथयति व्याख्याता, पूर्णात् परस्य नाम पूर्ण इति शब्दात् परस्य काकुद शब्दस्य लोपः वा स्यादित्यर्थः, नाम विकल्पेन लोपः भवति इत्यर्थः। कथं विग्रहः, पूर्णं काकुदं यस्य इत्येवं विग्रहः। समासः प्रातिपदिकसंज्ञा सुब्लुक् पूर्ण काकुद, विकल्पेन लोपः। तर्हि यत्र यस्मिन् पक्षे लोपः भवति तस्मिन् पक्षे पूर्णकाकुद् इति वावसाने इति विकल्पचर्त्वेन रूपद्वयं लभ्यते। यत्र लोपः न भवति तत्र पूर्णकाकुदः इत्येव भवति। पूर्णं काकुदं नाम तालु यस्य सः भवति किं, पूर्णकाकुत् अथवा पूर्णकाकुतः इति। एवं किल इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रमस्ति सुहृद्दुर्हृदौ मित्रामित्रयोः इत्यस्ति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सुहृद्दुर्हृदौ इति वर्तते। प्रथमा विभक्तेः द्विवचनं भवति। सुहृच्च दुहृच्च सुहृद्दुर्हृदौ एवं रीत्या विग्रहः। मित्रामित्रयोः सप्तमी विभक्तेः द्विवचनं भवति। मित्रञ्च अमित्रञ्च, मित्रामित्रे तयोः, मित्रामित्रयोः एवं रीत्या भवति। पदद्वयेपि तत्र इतरेतरयोगद्वन्द्वः भवति। बहुव्रीहौ समासाः इत्यादयः तत्र अनुवृत्तयः अधिकाराः च यथापूर्वम् अनुवर्तन्ते। अस्तु, कोऽर्थः कथयति, व्याख्याता कथयति, यथासङ्ख्यम् अभिप्रेत्य उदाहरति। नाम सुहृद्दुर्हृदौ इत्येतौ अपि द्वौ एव स्तः। यस्मिन् अर्थे इमौ निपात्यमानौ वर्तते तौ अर्थौ अपि द्वौ एव स्तः। अतः यथासङ्ख्यमनुदेशः समानाम् इति परिभाषा उपतिष्ठते इत्यर्थः। अतः इति अभिप्रेत्य उदाहरति। अस्तु, उदाहरणं तु द्रक्ष्यते, पश्चात् पूर्वं सूत्रार्थं पश्यामः। मूले पश्यन्तु। सुदुर्भ्यां हृदयस्य हृद्भावः निपात्यते इति। नाम सु इति एतस्मात् परः यः हृदयशब्दः, तस्य हृदयशब्दस्य हृद् इति भावः अथवा हृद् इति आदेशः निपात्यते। एवमेव दुर् इत्यस्मात् परः यः हृदयशब्दः, तस्य हृदयशब्दस्य स्थाने अपि हृद् इति भावः निपात्यते इत्यर्थः। एवं खलु। अतः तत्र उदाहरणं पश्यामः। सुहृन्मित्रं सुहृद् अमित्रः, सुहृन्मित्रम् इति एकम् उदाहरणं साधनीयं। वस्तुतः उदाहरणं तु किं साधनीयं, सुहृत् इत्येव। दुहृदामित्रः, दुहृद् अमित्रः, अत्र उदाहरणं साधनीयमस्ति दुहृद् इति। अस्तु, तर्हि तत्र सुहृत् इति पदम् आदौ साधयामः। कथं विग्रहः, सु अर्थात् शोभनं हृदयं यस्य सः सुहृत्। कः अलौकिकविग्रहः, सुहृदय। एवं खलु। अनेकमन्यपदार्थेन समासः प्रातिपदिकसंज्ञा सुब्लुक्। सुहृदय इत्यवस्थायाम् एतेन सूत्रेण हृदय शब्दस्य स्थाने हृदभावः अथवा हृदादेशः निपात्यते। किमायाति, सुहृद् विकल्पचर्त्वेन रूपद्वयं लभ्यते। सुहृत् सुहृद्, तत्र
सुहृद नाम मित्रम् इत्येव अर्थः। यथा मित्रामित्रयोः अर्थः अपि उक्तः खलु। मित्रार्थे गम्यमाने एव प्रकृते सुशब्दात् हृदयशब्दस्य हृदादेशः इति भावः, सः निपातितः। अतः तत्र तु यरोनुनासिकेनुनासिको वा इत्यनेन सन्धिवशात् मध्ये न इति श्रूयते। तत्र सुहृद् दकारस्य न इति श्रवणं जायते, अतः सुहृन्मित्रम् इत्युच्यते। अग्रिमः शब्दः साधनीयः दुर्हृद इति। दुष्टं हृदयं यस्य सः भवति दुर्हृद, एवं खलु। अतः तत्र दुष्टार्थे दुर् इति स्वीक्रियते। दुर्हृदय समासादिकार्याणि पूर्ववत्। एतेन सूत्रेण तत्र हृदय इति शब्दस्य हृद् इति हृद्भावः निपात्यते। अतः दुर्हृद इति सिद्ध्यति। तस्य विशेषणं दत्तं मूले अमित्रः, यस्य हृदयं दुष्टं वर्तते, अस्मान् प्रति यस्य भावाः उत्तमाः न सन्ति, अस्माकम् अहितम् इच्छति यः, सः कदापि मित्रं भवितुम् अर्हति वा? न खलु। अतः सः तु अमित्रमेव भवति इति। परन्तु प्रकृते दुहृदमित्रः, तत्र अमित्रः इति पुल्लिङ्गे यः व्यवहारः कृतः सः तु चिन्त्यः मूले। अन्यत्र पाठः तथैव दृश्यमानः वर्तते। यतः प्रकृते मित्र इति शब्दः पुल्लिङ्गे स्वीकृतश्चेत् तर्हि तत्र सूर्यार्थः भवति। मित्रशब्दः पुल्लिङ्गे सूर्यार्थः भवति। अपि च प्रकृते अमित्रः इति यद् विशेषणं दत्तं, दुहृद अमित्रः इति यद् विशेषणं दत्तं, तत्तु तत्र तु बहुव्रीहिः आश्रयितुं न शक्यते। अविद्यमानं मित्रं यस्य, सः अमित्रः। अविद्यमानपुत्रः यस्य सः अपुत्रः इत्यादिवत् अविद्यमानं मित्रं यस्य सः अमित्रः। सः अमित्रः दुहृद अस्ति इति तु अत्र विवक्षा नास्ति भोः। अतः प्रकृते अमित्रः इति न युज्यते, अमित्रम् इत्येव वक्तव्यं खलु। दुहृद अमित्रम् इति, नामित्रम् अमित्रम्। पुल्लिङ्गप्रयोगः नायं युज्यते इति मम भाति। प्राचीनग्रन्थे एकवारं पश्यामः काशिकायाम्। सुहृद इत्यत्र सुशब्दात् परस्य अस्तु। सुहृद दुहृद इति निपात्यते। यथा संख्यं मित्रामित्रयोर्वाच्ययोः समासान्तः सुहृद इत्यत्र सुशब्दस्य परस्य हृदय शब्दस्य हृदादेशो भवति। एकवारं काशिका द्रष्टव्या। यद्यपि मया सद्य प्रथमावृत्तिग्रन्थः दृष्टः। सुहृद दुर्हृदो मित्रामित्रयोः। सुहृदयः कारुणिकः, दुर्हृदयः चोरः। अस्तु, सुहृद दुर्हृद इति निपात्यते। यथा संख्यं तथा न प्रयुक्तं वर्तते। अतः न युज्यते इत्येव मे भाति। किम् अमित्रः इति प्रयोगः, अमित्रम् इत्येव वक्तव्यं। यथा सुहृन् मित्रं भवति तदा दुहृद अमित्रः भवति इति। अतः अयं मूलगतः दोषः भाति मम। कुतः? यतः बहुव्रीहिस्तु तत्र आश्रयितुं न शक्यते इत्येव। नागेशेन किमपि उक्तं वा इति पश्यामः। सुहृद् दुर्हृदौ मित्रामित्रयोः।
नास्ति किमपि, चिन्ता नास्ति। न युज्यते इत्येव मम मतिः। तथापि भवतां श्रोतॄणां बुद्धौ यदि किमपि कश्चन विशेषः यदि स्यात् तर्हि अवश्यं सूचयन्तु। अग्रे कथ्यते किम्, अन्यत्र सुहृदयः दुर्हृदयः, यत्र मित्रत्वम् अथवा अमित्रत्वम् इति न विवक्षितं भवति। सामान्येन कथयामः, अयं तत्र शोभनं हृदयं यस्य सः अस्माकं मित्रमेव भवतु इति नास्ति। यथा कश्चन कारुणिकः भवति, तस्य हृदयं शोभनं भवति, परन्तु अस्माकं तेन सह मैत्री नास्ति, सः अस्माकं मित्रं नास्ति। अतः सः कारुणिकः सुहृदयः भवितुम् अर्हति। एवं चोरः अस्माकम् अमित्रम् अस्ति इत्यपि नास्ति। चोरः अस्ति, अस्तु भवतु, अस्माकं सह मित्रम् अमित्रम् इत्यादि विषयः एव नास्ति। अतः सः तु दुर्हृदयः इत्येव वक्तव्यम्। कोऽपि अमित्रम् अस्माकम् अस्ति यदि, तर्हि एव तत्र हृदादेशः निपातनीयः, नान्यथा इति। अतः मित्रामित्रयोः अर्थयोः यत्र उपस्थितिः न भवति तत्र तु हृद्भावः न निपात्यते, तत्र हृदयशब्दः यथावत् श्रूयते। अतः सुहृदयः दुर्हृदयः इति एवं रीत्या प्रयोगाः भवन्ति इत्यर्थः। तर्हि अद्यतनपाठे एतावदेव, अस्मिन् सूत्रे च एतावानेव विशेषः वर्तते। अग्रिमं विषयम् आदाय वयम् अग्रिमे पाठे उपस्थिताः भवामः। एतावत्पर्यन्तम् अस्माकम् अयं 34 पाठः समाप्तिं गतः। 35 पाठः अग्रे आरप्स्यते। भवतु मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः शुभदिनम्।